ஃபோன் ஃபால்ட் ஆகி போச்சு. அதனால் நடுவில் விட்டு போச்சு. நம்ம பாராயணம் பண்ணலாம். அந்த ருக்மிணி பிரணய ஸ்லோகம் ரொம்ப அருமையான அத்தியாயம். அது நம்ம நடுவில் விட்டு போச்சு. சரி, ஓகே. அது षष्ठतमो अध्यायः 60வது அத்தியாயம். 10வது ஸ்கந்தம் 60வது அத்தியாயம் பாராயணம் பண்ணலாம். அது षष्ठतमो अध्यायः. श्रीसुवाच अर्कित सुखमासीनं सदल्पस्तम जगद्गुरुं पदिं पर्यचरत् वैष्मी यजनेन सखीजनैः यश्चैदल्ललिगाभस्मं सुजत्यत्यावधीश्वरः सखीजातः स्वसेदनं भवविदाय यदुष्वचः तस्मिन्नन्तर्गृहे प्राचीनमुक्ता धाम विलम्बिना विराजितः विधाननः मणिमयैरभिः मल्लिकातामभिः पुष्पैर्तिरेव कुलनादितैः चालन्त्र प्रविष्ट च गोपिश्चन्द्रमरुमसो अबलैः पारिजात वनामोद वायुनत्यानशालिना द्रविरघुर्जहि राजन् जलान्त्र विदितगदैः भयपरिणवे सुप्रहे पर्यङ्के कशिपोत्तमे उपदस्ते सुखासीनं जगदामीश्वरं पदिं बाणभजनमादाय रत्नदण्डं रसगीकरात् तेन विजयते देवी उपासं चक्र ईश्वरम् सौभाच्युतं कोणगिरिः मणिनोप्राप्त्यां रजः अङ्गुलीयं बाल्यभजनाग्रहस्थ अस्त्रान्तकोड कुचकुङ्कुम शोणहार भाषा विदम्ब तदया च परात्यकाञ्च्या ताम्ररूपिणीं श्रियमनन्त्य कदिम निरीक्षः जानिलयः तद् अनुरूपरूपः प्रेतस्यमन्नलककुण्डल निष्कण्ड वस्त्रोल्लसत् स्मितसुतां हरिरापभाषे श्रीभणोच राजपुत्री सदा भूपैर्लोकबाल विभूषिभिः महानुभावैः श्रीमद्भिः रूपोदार्य बलार्जितैः दानप्राप्तानात्यतः हित्वा चैत्यादीन् स्मरदुर्मदान् तत्प्रातस्तपित्रा जः कस्मान्नः वैवृषे असमान् राजप्यो विप्यधः सुप्रसुमुद्रमा शरणं गदान् बलवद्भिः कदत्वेषण प्रायस्त्यक्तं सुभासनान् अस्पष्टवात्मनं रूपसाम् अलोकपदमीयुषाम् आस्थितः पदवीं सुप्रः प्रायः सीदन्ति योषितः निष्किञ्चन वयं सस्वन् निष्किञ्चन जनप्रियः तस्मात् प्रायेण न ख्यातः मां भजन्ति सुमत्यमे निष्किञ्चन वयं सस्वन् निष्किञ्चन जनप्रियः तस्मात् प्रायेण न ख्यातः मां भजन्ति सुमत्यमे यैरात्मसमं यत्तम जन्मैश्वर्य कृतिर्भव तयोर्विवाहो मैत्रिचः नोत्तमादमयोः क्वचित् वैदर्प्यदत्त अभिज्ञायः त्वया दीर्घ समीक्षयः वृथा वयं गृहे गुणैर्हीना भिक्षुभिः श्लाघिता मुदः हतात्मनोरूपं वैः भजस्व क्षत्रियशवं येन त्वमाशिष सत्यहिहामुत्र च लप्स्यसे चैत्यसाल्व जरासन्ध तन्दवक्त्रादयो नृपः अमर्त्यशन्ति वामोर्ऋक्मि चाभि तवकृजः तेषां वीर्यमदान्ताणां तृप्ताणं स्मयं नृत्यये आनिदासि मया वक्त्रे तेजः अपहरदा सदा उदासीना वयं नृणमन्नस्त्र्यक्षपत्यात् कामुकाः आत्मलप्त्या अस्महे पुनः गेहेयं ज्योतिरक्रियः श्रीशुवाच यदा उक्त्वा भगवान् आत्मानं वल्लभामिव मन्यमानम् अविश्लेषत् तत्तर्पक्नम् उपारमत् इति त्रिलोकेश पदे तदा आत्मनः प्रियस्य देव्या शुद्ध पूर्वमप्रियम् आश्रित्य वेद हृदय जातवे वधुश्चिन्तां तुरन्तं रुदति जगामः पदा सुजातेन नकारुणश्रिया भुवं लिगन्त्यश्रुभिरञ्चनासितैः आसिञ्चति कुङ्कुमरोषितौ स्तनौ तस्थौ अधो मुख्यम् अधि दुःखरुत्तवाक् दस्य सुदुःखभय शोकविनष्टबुद्धे हस्तस्त्रदत् वलयो हस्तश्रदत् वलयो व्यजनमपवाद देहस्य विक्लपदीयः सहसैव मुह्यन् रम्भे वायुविहदा प्रविकीर्य केशान् तदृष्ट भगवान् कृष्णः प्रियायः प्रेमपन्तनम् हास्य प्रौढिम् अजानन्त्यः कर्णः सो अन्वगम्बद पर्यङ्गतवरुह्यासो तामुत्थाप्य चतुर्भुजः केशं समुख्य तत्पत्रं प्रामृजत् पद्मपाणिना प्रामृज आशुगले यत्र स्तनोः च वहदो शुच आश्लिष्य बाहुणराजन् आनन्द्य विषयं सदिं सान्त्वयामास सान्त्वक्यः कृपया कृपणां प्रभुः हास्य प्रौढि प्रमच्चित्तम् आददर्हां सदां गतिः श्रीभणोच माम वैदप्यसो यदः जानित्वं मत्परायणं तत्त्वचः स्वदुःखामिनः श्वल्या आचरितमङ्गने मुखं च प्रेम संरम्भ स्फुरितादरवीक्षितुं कटाक्षेवार्णाभाङ्गं
सुंदर भ्रूगुड़ी तड़म अयं हे परमोल्लाभ गृहेषु गृहमेदिनम यन्नर्मैर्नियते व्यामः प्रियः वीरभामिनी श्रीशुकोवाच सैवं भगवदराजन वैदर्पि परिसंप्ततः ज्ञात्वा तत्परिसासोक्तिं प्रियत्यागमयं जहो प्रियत्यागमयं जहो अपाशरसवं पुंसां वेक्षन्ते भगवन् मुखं सविरडहासरुचिरस्मित स्निग्धाभाङ्गेन भारत सविरडहासरुचिरस्निग्धाभाङ्गेन भारत रुक्मिणीवाच अन्वयं यदत् अरविन्दविलोचनाः यद्वै भवान् भगवतो असदृशी विपुम्नः स्वस्वे महिम्नि आविरदो दब्वहम श्रेयसः क्वाहं गुणप्रकृतिर् अग्निगृहीतपादः सत्यं भयादिव गुणेभ्य वरुक्रमान्त सेते समुद्र उपलम्बन मात्र महात्मा नित्यं गजेन्द्रियगणैः कृतविग्रहस्त्वं त्वत्सेक बगैर्नृपपदं विदुतं तमोन्तं तद्वाद्वत्वं हरन्त जुषां मुनीनां आत्मास्फुटं नृपशुभिर्ननु दुर्विभाव्यं यस्माद् अलौकिकम् इवे हिदम् ईश्वरस्य भौमस्तवे हिदमदो अनुये भवन्तं निष्किञ्चनो न भवान् न यदो अस्ति किञ्चित् यस्मै बलिं बलिभुजः अभि हरन्त्यजात्याः नत्वा विदन्त्य असुत्रभो अन्धकम् आट्यदान्ताः प्रेष्टो भवान् बलिभुजामपि दे अभितुप्यं त्वं वै समस्त पुरुषात्मयो फलात्मः यत्पाञ्चया सुमतयो प्रसिदन्ति कृष्णं तेषां विभव समुचितो भवतः समाजः पुंसस्त्रियाश्च तदयो सुखदुःखिनोर्न त्वन्यस्तदण्डं मुनिभिर्गदितानुभाव आत्मदश्च जगदामिति देवृतो असि हित्वा भवद्ब्रुव उदीरदकालवेकत्वस्ता शिशो अंच भवनाकपदिन्न कुतो अन्ये भवन्नाकपदिन्न कुतो अन्ये त्याज्यं वशस्तव वदाकृज पर्यस्तु भुवान् यत्राभ्यसाङ्ग नणदेन जहत्तमां त्वं सिंहो यदा स्वबलिभीष पशुन स्वभागं तेभ्य भयात् यद्वदतिं शरणं प्रपन्नः यत्पाञ्चया नृपशिखामणयो अंगवैन्य जायन्त नाहुषं गयादय ऐकपत्यम राज्यमसश्च विसुर वनमाम्बुजाक्ष सीदन्ति ते अनुपदवेन्त इहास्थिता किं कान्यं वशयत् तव पाद सरोज गन्तं आक्राय सन्मुखरितं जलदाभवर्गं लक्ष्म्यालयं तु अभिगणय्य गुणालयस्य मध्यः सदोर्भयमर्थ विविक्तदृष्टिः तन्त्वानुरूपम् अपजं जगदामदेशम् आत्मनमत्र च परत्र च कामपूरमं चान्मे दवाङ्ग्रिरणं श्रुतिभिर्भ्रमन्त्या य वै भजन्तं पवयात्य अन्तर्दापवर्गः तस्यास्वयस्योर् अच्युत कृपा भवतोपदिष्टाः श्रीणां गृहेषु करकोष्प बिडालभृत्याः यत्कर्णमूलम् अधिकर्षण नोपयायात् युष्मत्कथः मृड विरिञ्च सभासु गीता तक् स्मशु रोम नखकेश पिटत्त पंतर मांसास्ति रक्त कृमिविट्टे कप पित्तवादम जीवश्चपं भजति कान्तं मदिर विमूढ़ः यादे पदाब्जं महरन्तमधिकृति स्त्री हस्तं भुजाक्ष ममदे चरणानुराग आत्मन सदस्य मयि चान् अधिरिक्त दृष्टेः यस्य प्रत्यय उपात रजो आदिमात्र मामेक्षसे तदुहनः परमाणुकम्बाः नैवालीकमहं मञ्जे मदस्वशस्ते मधुसूदनः अम्बायाः इव प्रायः कन्यायाः स्यात् क्वचित् विडयश्चापि पुंसर्य मणो अप्येति नवं बुधो असदिं न विब्रूयात् दां विप्रत्युपयच्युतः श्रीभुवनो च सात्यदश्रोतकामेस्त्वं राजपुत्री प्रलम्बितः मयोदितं यदन्पात् सर्वं तत्तु सत्यमेव हि यान् कामयसे कामन् मय्य कामाय भामिनीं सन्ति एकान्तभक्तस्तव कल्याणी नित्यतः उबलत्वं परिप्रेम पादिपत्यं च दे अनगे यत्वाक्यश्चाल्यमाणाया न धीर्मयि अपकर्षिता एवं भजन्ति दाम्पत्ये तपसा व्रतचर्यः कामात्मानो अपवर्गेशं मोहिता मम मायया मां प्राप्य मानिन्य अपवर्ग संपदं वाञ्छन्ति ये संपद एव तत्पदिं देमन्दवाक्य निरय अभि ये नृणाम मात्रात्मकत्वान् निरयः सुसंगमः दृष्ट्याङ्गृहेस्पर्य सकुन्मयि दृष्ट्या गृहेस्पर्यी असकृन्मयि तया कृदान वृत्तिर्भवमोचनी कलिः सुदुष्करासौ सुधरां दुराशिषो ह्यसुम्पदाय लिखितिञ्चश स्त्रिया
न तादृशीं प्रणयिनीं गृहिणीं गृहेषु पश्यामि मानिनी यदा पश्यामि मानिनी यया स्वविवाहकाले प्राप्तं ध्रुवन् अपगणय्य रहो हरो मे प्रस्तापितः उपसद सत्कतस्य पादुर्विरूपकरणं यदि निर्जितस्य त्वत्पाहपर्वणि च तत्पदम् अक्षकोष्ट्यां दुःखं समुत्तम असवम् अस्मदयोगविद्या नैव प्रवी किमपि तेन भयं जितास्ते दूतस्तया आत्मलपने सुविविक्तमन्त्रः प्रस्तापितो मयि चिरा यदि शून्यमेतत् मत्वा जिहास इदमङ्गमनन्ययोग्यम् दृष्टेत तत्त्वयि वयं प्रतिनन्तयामः। श्रीशुवाच एवं सौहृदसंलापे भगवान् जगदीश्वरः स्मरतः रमया रेमः नरलोकं विडम्बयन् तदान्यासमभिः विपुर्गृहेषु गृहवाणिव आस्थितो गृहमेदीयान् धर्मं लोकगुरुर्हरिः श्रीहरि इति श्रीमद्भागवते महापुराणे दशमस्कन्धे उत्तरार्धे कृष्णरुक्मिणी संवादो नाम षष्ठतमोऽध्यायः। श्रीहरे नमः। शरणं शरणं गोपिकार्जुन स्मरण गोविन्द गोविन्द जय जानिकान्त स्मरण जय जय राम राम। अदे षष्ठतमोऽध्यायः। श्रीशुवाच एकैकशस्ता कृष्णस्य पुत्रं दशदशाफलः अजिजनन् अनुममान् विदुः सर्वात्मसम्पदा गृहात् अनपगम वीक्षः राजपुत्री अच्युतं स्थितं प्रेष्ठं निमंसत स्वं न तत्तत्त्वविदं स्त्रियः सर्वब्जकोशपतनायतं बाहुनेत्र सप्रेमहास रसवीक्षित बल्कुजल्पिः सम्मोहिता बहवदन मनोविजयतं स्वैरप्रमिः समसगन् वनितापि पुंनः स्मायावल्लोकलभदर्शित भावहारि भ्रूमण्डल प्रहित सौहृद मन्द्रसौण्डः पत्न्यस्त षोडश सहस्रम् अनङ्गबाणैर्यस्केन्द्रियमपि मुदितं हरणेर्न शेकुः यत्तं रमापतिमवाप्य पतिं स्त्रयस्तः ब्रह्मादयो अभिनविदुः पदवीं यदीयां वेजुर्मुदा वेदमेदित यानुराग हासावलोकनवसङ्गम लालसात्यं प्रद्युद्गमासन वराहणपात शौच ताम्बूल दर्शमन वेचनं गन्धमाल्यैः केशप्रसार शयन स्नवनोपहार्यै दाशे सदा अपि विपुर्विदधुः स्म दास्यं तासां दशपुत्राणां कृष्णस्त्रीणां पुरोदिताः अष्टमहिष्यस्तत्पुत्रान् प्रत्युम्नादे गृणानि मे चारुदृष्टसुतेनश्च चारुदेहश्च विद्यमान् सुचारुचारुगुप्तश्च भद्रश्चारुस्तदापरः चारुतन्त्रोपचारश्च चारुश्च दशमो हरेः प्रत्युम्न प्रपुका जातः कृपिण्यां नावमापिदुः बाणो सुबाणुः स्वर्बाणुः स्वबाणुर्बाणुमस्तदा चन्द्रबाणो बृहद्बाणुरादिबाणुस्तदा अष्टमः श्रीबाणु प्रतिबाणुश्च सत्यभामात्मजा दश सांब सुमित्र पुरुजित् छदशिश्च सहर्षजित् वजिगच्छत्रकेतश्च वसुबाणु द्रविडकदुः जाम्बवत्या सुदाह्येते साम्पत्या पितुसम्मदाः वीरश्चन्द्रो अश्वसेनश्च चित्रगुरुवेगवान् नृपुषः आम शङ्गुर्वसुः श्रीमान् कुन्दिर्नाक्नजितेः सुधाः शङ्गुर्वसुः श्रीमान् कुन्दिर्नाक्नजितेः सुधाः श्रुतकविर्वृषो वीरः सुबाहुर्नपत्र एकलः शान्तिदश पूर्णमस कालिद्य सोमकापरः प्रघोषो गात्रवान् सिंहः बलप्रबल उत्पकः मातयः पुत्र महाशक्तिः सकवोजो अपराजितः मृगोशः निलोकृत्र वर्तनो अन्नादि एव चः महाशः पवनो वक्ष्णिर्मित्रविन्दात्मजा श्रुतिः सक्रामजित् बृहत्सेनः सुरः प्रहरणो अर्जित् जयसुभद्र भद्राय वाम वायुश्च सत्यकः दैत्यमास्ताम्रदप्तात्या रोहिण्यास्तनया हरेः प्रत्युम्न चाण्डिरुत्त अभूत् रुक्मवत्यां महाबलः पुत्र्यां तु रुक्मिणो राजन् नाम्ना भोजकडेपुरे एदशपुत्रपौत्रश्च बभूवुः कोडिसोन्दवम् आदरकृष्णजातनं सहस्राणि च षोडश राजवाच कथं रुक्मी हरिपुत्राय प्रादाद्यहितरं जिति कृष्णेन परिभूतस्थं हन्तुं रन्त्रं प्रतीक्षते वेददाख्या हिमे वित्पन् तुषोर्वैवाहिकं विदः अनागतम् अधीतं च वर्तमानम् अतित्रियं विप्रकृष्टं व्यवहितं सम्यक् पश्यन्ति योगिनः। श्रीशुकुवाच वृतस्वयंवरे साक्षात् अङ्गयुधस्तया राक्षसमेत निर्जत्यः जहरैकरतो युधि यत्यपणस्मरण वैरं रुक्मिः कृष्ण अवमानितः यदरत् भागिनीयेय
वाहिनीयाय सुतां कर्मन् ससुप्रियं रुक्मिण्यास्तानयाम राजन् कृतवर्म सुतः बर्हि उपयम विशालाक्षं कन्यां चारुमतिं किल दहित्राय अनिरुद्धाय पौत्रं रुक्म्या ददात् हरेः रोचनं वत्तवैरो अभि ससुः प्रियचिकित्सया जानन् अधर्मं तत् यौनं स्नेहपाषाणुपन्तलः तस्मिन् अप्युदिके राजन् रुक्मिणी रामकेशवः पुरं भोजखडं जग्मुः सांब प्रत्यं न घातयः तस्मिन् निवृत्ते जगवत्ता है हालिंग प्रमुखांड वह तृप्तस्ते रुक्मिणं तस्य बलमक्षैर् विनिर्जयः अन्नक्षये ह्ययं राजन् अभिः तत्प्रसन्नं महत् इत्युक्तो बाणमाहूय तेन क्षये रुक्म्यदेव्यते सदं सहस्रमयुधं रामस्तत्र ददे पणम् सद रुक्म्या अर्यत् तत्र कालिङ्गः प्रवसत् बलं तन्दं सन्दर्शयन् उच्चैत् न मृष्यत् तत् हलायुधः अदलक्षम रुक्म्यकृष्णात् लहं तत्र जयत् बलः जितवान् अहमित्याह रुक्मी कैदवमाश्रितः मन्विनाक्षुभिदः श्रीमान् समुद्रैव पर्वणि जातरणाक्षो अदृशा न्यर्पदम ग्रहमादते तं चापि जितवान् रामः धर्मेणाचलमाश्रितः रुक्मी जितं मया त्रेमे वदन्तु पार्ष्णिका यदि तदा प्रवीण नववाणिः बलेनैव जितो क्लमः ग्रहः धर्मदवचनेनैव रुक्मी वदति वै वृषा तामणतृत्य वैदर्पो दुष्टराजन्य चोदितः संघर्षणं परिहसन् पभाषे खालचोदितः नैव अक्षको विदायुजं को बलः बणको चरः अक्षैर् अक्षैर् अक्षदिव्यन्ति राजनः बाणश्चन्न पवातृषः रुक्मिणैवम् अधिक्षिप्तो राजभिश्चोपहासितः तत्र परिकमुत्यम्य जक्ष्णे तम द्रुम्न संसदि कलिङ्गराजं तरसा गृहीत्वा तशमे पदे तन्दान् अपादयत् कृत्यो अहसत् विवृते त्वचैः अन्ये निर्पन्न बाहुर शिरसो रुद्रोक्षिताः राजन् दुत्रुभुर्वेदाः बलेन परिकार्तिताः लिखते रुक्मिणी शयश्याले अप्रवृत्त सात्प्रसाद वा रुक्मिणी बलयो राजन् स्नेहभङ्गभयात् हरिः अतनृत्तं सखभुजया परम् अलं समर्प्य ययुः कुशस्थलिं रामोदयो भोजखडात् दशार्कः सित्तागिलात् मधुसूदनाश्रयाः श्री हरे नमः शरण शरण गोविंदा जीवन स्मरण गोविंद गोविंद जय जानिका तस्मन जय राम राम हरिमेण शंकर नारायण युद्धम அதற்கு சசிதமத்திய ராஜவாச்சம் அதில் 2 பேரும் ஒன்று தான். அதுபோல் நாடகம் நடிக்கிறாங்க. சங்கர நாராயணன் யுத்தம் பண்ணுற மாதிரி பாணாசுரம் கதை வருது. ஊஷா பரிநிர்ணயம், ஊஷா விவாகம். அதற்கு சசிதமத்திய ராஜவாச்ச பாணசிய தனயாம் ஊஷாம் ஊஷாம் உபயமே யதுத்தமः உஷா இல்லை ஊஷாம் ராஜவாச்ச பாணசிய தனயாம் ஊஷாம் உபயமே யதுத்தமः தत्र वित्तम अवतर् घोरम हरिशंकरयोर महत् एतत् सर्वं महायोगिन समाख्यातमर्हसि शेषगोवाच बाणपुत्र सदस्यष्टो बलिरासिन्न महात्मनः येनः बामणरूपाय हरि अदाय मेदिनी तस्य रस सुधा बाणः शिवभक्तिरथः सदा मान्यवदान्यद्धिमंशः सत्यसन्तो दृढव्रतः सोनिदाख्यपुररम्यस्य राज्यमहरोत् पुरां तस्य सम्भवप्रसादेन किङ्करायिव दयावरः सहस्रबाहुर्वाद्यनः ताण्डवे अदोषयन् मृडं भगवान् सर्वभूतेश शरण्यभक्तवत्सलः वर्ण छन्दयामास सदम भव्रे पुरादिपं स एकदा आह गिरिशम् आश्वस्तं वीर्य दुर्मदः किरीटनार्कवर्णनः संस्पृशं तत्पदाम्बुजं नमस्ते त्वं महादेव लोहानं गुरुमीश्वरं पुंसाम् अवर्णकामानं कामभूरामराङ्ग्रीपं द्वसहस्रं तया दत्तं परं भारय मे अभवत् त्रिलक्ष्यं प्रतियोत्तारं न लेभे तत्र ते समं काण्डत्य निपृते दिग्गजानहम् आचार्यं स्वर्णगन्त्रीन् वेदस्तावे प्रदुत्रुः तत्सत्त्वभगं कृतः कैदस्ते भज्यते वेदा तद्दर्पक्तं भयन्मूढः संविगं मत्समेन ते यत्र कुमुदष्टः स्वगृहं प्राविशन्त्रुव प्रदीक्षणे गिरिशादेशं स्ववीर्यनशनं कुदिः तस्योषा नाम दुःखिता स्वप्ने प्राप्तिर्न रतिमे कन्यालपदकान्तेन प्रागदुष्टेन स तत्र तमपश्यन्ते क्वासि खनतेति वादिनी सखिनं मत्य उत्तस्त विह्वलात् क्रीडिता पुरुषं बाणस्य मन्त्रिकुम्भाण्ड
चित्रलेखाच्च तत्सुता सख्य पृच्छते सखी भूषाम कौतूहल समन्विता तत्त्वं रघेयसे सुप्रो कीर्तस्ते मनोरथः हस्तकर्णते अत्यापि राजपुत्री उपलक्ष्ये ओचोवाच दृष्ट कश्चन नरक स्वप्ने श्यामः कमललोचनः पीतावास बृहद्बाहुर्वर्षितं हृदयङ्गमः तमः मृगे कान्तं पायित्वातरं मधु पापि अधः स्पृहयतिं श्रुत्वा मम विजनार्णवे चित्रलेखोवाच व्यसनं अपकर्षामि त्रिलोक्यां यदि भाव्यते तमानेश्य नरं यस्ते मनोहर्ता तमादिश एतत् देवकन्दर्वसिद्धचारण पन्नकान् दैत्यविद्याधरण रक्षण मणिजांश्च यदा यदा लिखत् मणिजसा वृष्टिन् सूरमाणकदन्तिकं वलिगत् रामकृष्णच्च प्रत्युम्नवीक्ष्य ललितर्जिता अनिरुद्धं विलिखितं इक्षोषावाङ्मुखी हर्या स्व असु इति प्राह स्मयमाणं हीपते चित्रलेख तमाज्ञाय पौत्रं कृष्णस्य योगिनी यो विहाय स राजन् द्वारकां कृष्णपाणितां तत्र सुप्तं सुपर्जिङ्गे प्रात्यम्नयोहमास्थिता गृहीत्वा स्वरितपरम सखिः प्रियमदर्शयत् सा शतं सुन्दरवरम विलक्ष्य मुदितानना दुष्प्रक्ष स्वगृहे पुंभिरेमे प्राप्तिर्नृणा समं फलक्यवास शक्कन्द धूपदीप आसनादिभिः बाणभोजनभक्षैश्च वाक्यैः शुश्रूषयार्चितः कूढकन्यावरिः सस्वत् प्रवृत्तस्नेहया आहर्गणानमसमुपदेः ओषयाबहृदेन्द्रियः तां तथा यदिवीरणः भुज्यमाणं सदाव्रतां हेदुर्लक्षयान् चक्रुर् आविदां दुर्वच्छतैः बडा आवेदयान् चक्रुः राजंस्तः दुहिदुर्भयं यशेषदं लक्षयामाह कन्यायः कुलदूषणम् अस्माभिर् उक्तायास्तगृहे प्रभुः कन्यायः दूषणं दुष्प्रेक्षाया न विद्महे अदप्रव्यदितः बाणः दिखितः शुद्धदूषणः त्वरितः कन्याकारं प्राप्त आत्राक्षित् यदुत्पहम् कामात्मजं ते भुवनैकसुन्दरं श्यामं प्रसङ्गाम्बरम् अम्बुजक्षणं बृहद्भुजं कुण्डलकुन्तलत्पृशा स्मृतावलोकेन च पण्डिताननं दिव्यन्तवक्षैः प्रिय अविमृण्मयः तदङ्गसङ्गस्तनकुङ्कुमस्रजं बाहो तदनं मधुमल्लिका आश्रितां अस्याग्र आसीनम् आवेक्ष्य विस्मितः सदं प्रविष्टं मृदमाददायिभिर्बडिरनीकैः अवलोक्य माधवः उद्यम्य मौरं परिगं व्यवस्थितः यतान्तको दण्डधरो जिगांसया जिगक्षया दानपरितः प्रसल्पतः सुनो यदा सुकरयूथप अहनत् दे हन्यमानः भवनात् विनिर्गतः निर्भिन्नमूर्तोर्भुजा प्रदुत्रुः तं नागपाशिर्बलिनन्तनो बलिनन्तं स्वसैन्यं कुपितो भवन्तः पुरुषा पुषम शोक विषाद भक्षि विह्वला भक्तं निशम्य अश्रुकलाक्ष्य रौदिषीत् भक्तं निशम्य अश्रुकलाक्ष्य रौदिषीत् श्री हरे नमः शं गोविगार्जुन स्म गोविंद अदृशशिदमध्यायः शिशुवाच अवस्यतं चाणिदत्तम तत्पन्तनं च भारतः सत्पारभाषिकमास यदिर् अनुशोचताम् आर्ततत्त्वभाखन्य वार्तां वृत्तस्य कर्मस्य तयोः शोणितपरमप्रश्नैः कृष्णदेवतः प्रत्यनुयुधानश्च गतः साम्बो अदसारणः बन्धोपनन्दपत्रात्य रामकृष्णानुवर्तिनः अक्षयहिनिवेत्वादशभिः समेत सर्वतोदिशम् रुरुदुर्भाणनगरम समन्तात् सात्वदर्शभः वज्यमाणपुरद्यान प्राहर अट्टलगोपुरम् प्रेक्षमाणो वृषाविष्टस्तुल्यसैन्यो अभिनिर्जयो बाणतः भगवान् रुद्रः ससुतः प्रमदेर्वतः आरुह्य नन्दिवृषभं योधः रामकृष्णयोः आसे सुतमुलमं यत्तम् अद्भुतं रामहर्षणम् कृष्णसङ्कलयो राजन् प्रत्युम्नोहयोरपि कुम्भाण्डकोपकर्णाभ्यां वरेण्य सखसब्जकः साम्बस्य बाणपुत्रेणः बाणेन सह सात्यकः ब्रह्मादयो सुरादेशः पुण्यः सिद्धचारणः गन्धर्व अप्सरसो यक्षा विमाने द्रष्टुमागमन् सङ्कराणचराल् सौरि बोधप्रमदगुह्यकान् दागिनी यादुतानांश्च वेदानन्न सविनायकान् वेदमातृपिशाचांश्च कुष्माण्डान् ब्रह्मराक्षसान् द्रावयामास दक्षिणाग्रहे शरैः सार्गधनुच्युतैः पिदक्पिदानि प्रायुक्तः पिनाक्यास्त्राणि सार्गणे
प्रत्यस्तः समयामास साङ्गपाणिर् अविस्मितः ब्रह्मास्त्रस्य च ब्रह्मास्त्रं वायव्यस्य च पार्वतम् अग्नेयस्य च पार्जन्यं नैजं पाशुपतस्य च मोहयित्वा तु कीर्षं जुम्बणास्त्रेण जुम्बितं बाणस्य प्रदनं सौरे जघानासि कदेशुभिः स्कन्द प्रत्युम्न बाणौकैर् अद्यमानः समन्ततः अशोकवंशनो गात्रेभ्यः शिगिन आवाक्रमत् गणात् कुम्भाण्डकोपकर्णश्च वेदुर्वसरात्युदौ तोत्रवस्तत्तानि हदनादानि सर्वतः विसृज्यमानमस्वफलम दृष्ट्वा बाणो अत्यमर्षणः कृष्णमप्यत्रवत् सङ्ख्यरधित्वैव सात्विकीं धनुष्यां कृष्य जगवत् बाणः पञ्चशतानि वै एकैकस्मिन् सरौ त्वौ मन्थन्दरे रणदुर्मदौ एकैकस्मिन् सरौ त्वौ मन्थन्दरे रणदुर्मदः तानि चिच्चेद भगवान् परं श्रीयुगपत् हरिः सार्धदमास्मांश्च हत्वा सङ्गरम् अपूरयत् हनुमादकोडर नाम नक्तः मुक्तशिरोरुहः पुरा अवदस्तेः कृष्णस्य पुत्रप्राणारिरक्षया तदसर्गमुखो नग्नम् अणिरिक्षन् कदा कृशः बाणस्य तावत् विरदश्चिन्न तन्वा विशत् परमपित्राविधे बोधगणे जरस्तः त्रिशस्त्रीवात् अप्यतावदता सर्कं दशन्निव दिशो दश अथ नारायण देवस्तम अश्वाभ्यसिजत् ज्वरम माहेश्वर वैष्णवश्च युधादे जरावभौ माहेश्वर समाक्रन्दन वैष्णवेन वरथितः अळुत्वा अभयमव्यतः वेदो माहेश्वरो जरः शरणत्ते ऋषिकेशमुदुष्टव वेदाञ्जलिः जरौ वाच नमामि त्वानन्तशक्तिं परेशं सर्वात्मानं केवलं नक्तिमात्रं यस्मित्पत्तिस्थान संरोधहेतुं यत् ब्रह्मलिङ्गं प्रशान्तं हालोदैवं कर्मजीव स्वभाव द्रव्यं क्षेत्रं प्राण आत्मा विकारः तत्संगादो विजरोह प्रवाहस्तन्मायैषा तन्निषेधं प्रपद्ये नानाभावैर्वेलयैर्वोपपन्नैर् देवान् साधुं लोकसेतुं बिभर्षि हंस्युन् मार्गान् हिंसिका वर्तमानान् जन्मे दत्ते बारहाराय भूमेः तप्तः हंसे तेजसा तुत्सहेन सान्तोक्षणात्युल्पनेन जलेन तावदेहिनां ते अङ्घ्रिमूलं नो सेवेरन् यावदाशानुपत्ताः श्रीभगवानुवाच श्रीसहस्रप्रसन्नास्मि जयदुते मज्वरात् भयं यो न स्मरति संवादं तस्य त्वन्न भवेत् भयम् एतत् अच्युतमानन्दय मदो माहेश्वरो जरः बाणस्थशतमारूढः प्राकात्योत्स्यन् जनार्दनम् तदो बाहुसहस्रेण नानायुधधरो असुरः मुमोच कर्मकृतः बाणं चक्रायुधे अस्यास्यधो अस्त्रान् अस्त्रचक्रेण शूर्णेमिनः चिच्चेत भगवान् बाहुन शाखा इव वनस्पतिः बाहुषुच्चित्य बाणस्य भगवान् पपः भक्तानुकम्प्य उपव्रज्य चक्रायुधम् अपाशत श्रीरुद्रवाच तं हि ब्रह्म परं जयदुर्गुणं ब्रह्मणि वाङ्मये यं पश्यन्त्यामलात्मान् आकाशमिव केवलं नाभिर्नभो अग्निर्मुखमाम्बो रेदो चौ शेषमास श्रुतिरङ्घ्रिरोर्वी चन्द्रमणो यस्य दुःखक आत्मः अहं समुद्रो जडरं भुजन्त्रः रामाणि यस्य औषधयो अम्बुवाहः एषा विरिञ्च विदर्शना विसर्गः प्रजापतिर्हृदयं यस्य धर्मः स वै भवान् पुरुषो लोककल्पः तवावदर्हायम् अहुण्डतामन् धर्मस्य रूप्यै जगतो भवाय वयं च सर्वे भवतानुभाविता विभावयामो भुवनानि धत्तः त्वमेवाद्यः पुरुषो अद्वितीयस्तुर्य सदृक्हेदुर् अहेदुरीशः प्रदीयसे यदा विघरं स्वमायः सर्वगुणप्रसिद्ध्यै यदेव सद्यः प्रहितः छायया स्वया छायां च रूपाणि च सञ्जकास्ति एवं गुणेन अभिहितो गुणस्त्वम् आत्मप्रदीपो गुणिनश्च भूमन् यन्माया मोहितधियः पुत्रदारगृहादिषु उन्मज्जन्ते निमज्जन्ते प्रसक्ता वृजनार्दवे देवदत्तमेवं लब्धः नृलोकम् अजितेन्द्रियः यो नात्रियेत त्वत्पादश्च शोच्यो ह्यात्मवञ्चकः यस्त्वां विसृजते अत्य आत्मानं प्रियमेश्वरम् विपर्ययेन्द्रियार्थार्थं विषमत्यमृतं त्यजन् अहं ब्रह्मादविबुधः मणयश्च अमलाशयः सर्वात्मना प्रपन्नास्त्वमात्मानं प्रेष्ठमेश्वरम् तं त्वा जगस्थित्युदयान्तहेतुं
समं प्रशान्तं स्फुरदात्मदैवम् अनन्यमेकं जगदात्मकेदम् अपाबोर्गाय भजामि देवम् अयं ममेष्टो दैतो अनुवर्ति मया भयं तत्त्वममुष्य देवः संवत्यदं तत् भवतो प्रसादः यदा हि ते दैत्यपदो प्रसादः श्रीभगवानुवाच यदा भगवस्त्वं न कर्वाम प्रियं तव अवदयत्व्यवसिदं तन्महे सात्वनुमोदितम् अवत्ययं ममात्म्येष वैरोचनीय सुदो असुरः प्रसादय वरोदत्तो न व्यक्त्यो मे धवान्वयः सर्वोपशमनायास्य प्रवृत्तः बाहवो मयः शोधितं च बलमबोधे यश्च भारायुधं भुवः सत्वरास्य भुजः शिष्टा भविष्यन्त्य अजरामराः पार्षदमुख्यपदान कुतश्चित् भयो असुरः इति लब्ध्वा वयं कृष्णं प्रणम्य सरसासुरः रात्यं नृतमारोप्य सपत्वा समुपाणयत् अक्षखिन्या परिवृतं सुवाससमनं कृतं सपत्नीकं पुरस्कृत्य रुद्रानुमोदितः स्वराजतानिम समनं कृतं ध्वजैः सदोरणे रक्षितं मार्गचत्वराम् एवेश संगाणक तुन्दिविस्मनिर् अप्युत्ततः पौर सुहृद्विजादिभिः ये एवं कृष्णविजयं संकलेन च संयुगं संस्मरेत् प्रादुरुत्थाय न तस्य स्यात् पराजयः स्वराजधानीं समनं कृतं ध्वजैः सदोरणिरुक्षितं मार्गचत्वराम् एवेश संगाणक तुन्दिविस्मनिर् अप्युत्ततः पौर सुहृद्विजादिभिः ये एवं कृष्णविजयं संकलेन च संयुगं संस्मरेत् प्रातरुत्थाय न तस्य स्यात् पराजयः। ये श्रीमद्भागवते महापुराणे भागवतं दशमस्कन्धे उत्तरार्धे अनिरुद्ध आनयनं नाम 63तमो अध्यायः। श्रीरामचन्द्रः गोपिका जीवनस्मरणं गोविन्द गोविन्द जय जानिकान्तस्मरणं जय जय राम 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 श्री राम जय राम राम। अद चतुष्षष्टितमोऽध्यायः। श्रीशुकोवाच एकतो भुवनं राजन् जग्मुर् यदुकुमारकः विहत्तं साम्ब प्रत्यं न चारुबाणुकदादयः क्रीडित्वा शुचिं तत्र विषण्बद्धः पिपासितः जलं निरुदकैकोपिः ततुषु सत्त्वम् अद्भुतं कृगलासमगिरिनिपं वीक्ष्य विस्मितमानसः तस्य चोत्तरने रत्नं सकृष्टे कृपयान्विताः चर्मजैस्तान्तविः वासिर्बद्धः पदितमर्पकः नाशक्नुवन् समर्थत्वं कृष्णया आचक्र उत्सुकः तत्रागत्य अरविन्दाक्षो भगवान् विश्वभावनः विश्वजहार वामेनत्तं करेण स लीलया स उत्तमश्लोककराभिमृष्टः विहाय कृगलासुरूपं स उत्तमश्लोककराभिमृष्टो विहाय सत्यकृगलासुरूपं सन्दत्त चामिकरचारुवर्णः स्वर्गे अलङ्कारणम् अम्बरसृक् तत्र च विद्वानपि तन्निधानं जलश विज्ञापयितुं मुगन्तः कस्त्व महाभागबलेन्द्ररूपो देवत्तमं त्वां गणयामि ऋणं रसामि मम कदमेन कर्मणः सम्प्रापितो अस्म्यदुदर्ह सुपुत्र आत्मनमाख्याहि विवित् सदां नोः यन्मन्यसे नः श्रममत्र वक्तुम्। श्रीशुकोवाच इतस्मात् राजा सम्पृष्टः कृष्णेन अनन्तवर्तिना माधवं प्रणिपत्याः किरीटिना अर्कवर्चसा जगवोवाच जगो नाम नरेन्द्र अहम् इक्ष्वाकुतनयः प्रभुः दानिक्ष्वाक्यायमानेषु यदि ते कर्णम् अस्पृशं किं न ते अविदितं नादः सर्वभूतात्मसाक्षिणः कालेनाव्याहतदृशो रक्षयातापि तवाक्तया यावत्य सिगता यावत्यो दिवितारकः यावत्यो वर्षतारश्च दावधीरदताम् अस्मगाः पयस्विनीस्तरुणी शैलरूपः गुणोपपन्नः कपिल हेमशृङ्गिः न्यायार्जितः दुर्गकुलाः सवत्सः दुगुलमालाभरणा ददापहं स्वलंकृतेभ्य गुणशैलवत्यः शीतकुडिम्बेभ्य हृदव्रतेभ्यः तपस्वतब्रह्मपदान्यसत्यः प्रातं जीवेभ्यः द्विजपुङ्गवेभ्यः वहिरण्यायतनास्प हस्तिनः कन्यासदाशिस्तिलरूप्यशय्याः सदाशिस्तिलरूप्यशय्याः असंधिरत्नानि परिच्छतन् रथान् इष्टं च यक्षशरितं च पूर्तम कस्यचित् त्वचमुख्यस्य पृष्ठः गौर्मम गोदनेः संरक्तविदुषा सा च मया तत्तात् विजातये तां नियमानं तस्वामि दृष्ट्वावाच ममेदितं ममेदिः प्रतिग्राह्याः
तुगमहे तत्त्ववानिति विप्रो विपदमानो मामूषितुः स्वात्तसाधको भवान् दातापहत्येति तच्छ्रुत्वा मे अभवत् ब्रह्मः अनिनिदा उपो विप्रो धर्मवृक्षगतेन वै अवां लक्ष्यं प्रकृष्टानं दास्यं येषा प्रतीयतां भवन्तु अनुकृष्णीतं किङ्करस्याभिजानतः समुत्तरतमं पश्चात् पतन्तं नरी असुचौ नाहं प्रत्यच्छ वै राजन् इत्युक्त्वा स्वाम्यवाक्रमत् नान्यत् गवाम् अप्यायुधम् आयुधम् इच्छामि इत्यपरो ययुः एतस्मिन्नन्तरे याञ्जैर्दुरे निधौ यमक्षयं यमनः प्रश्नसत्राहं देवदेव जगत्पतिः पूर्वं त्वाम् अशुभं मुङ्क्षे हता उदाहो द्रपदे शुभम् आन्तदानस्य धर्मस्य पश्य लोकस्य भास्पदः पूर्वं देवाशुभं पुञ्चैति प्राह पतेति सः तावत् अत्राक्षमात्मानं कृकलासम पदं प्रभुः ब्रह्मण्यस्य वदान्यस्य तपसादासस्य केशव हृदयनाट्यापि वित्वस्ता भवत्सन्दर्शनात्तिनः सत्वं कथमं विभो अक्षिपदौ परात्मः योगेश्वरः सदिदृशाम् दृशामल प्रत्युपाप्यः साक्षात् तदोक्षज पुरव्यसनान्तबुद्धेः स्यान्मे अनुदृश्य इह यस्य बपापवर्गः देवदेव जगन्नाथ गोविन्द पुरुषोत्तम नारायण ऋषिकेश पुण्यश्लोक अच्युताब्जय अनुजानीहि मां कृष्ण जान्यं देवगतिं प्रभुः यत्र क्वापि सतश्चेदो भोग्यान्मे त्वत्पदास्पदम् नमस्ते सर्वभावाय ब्रह्मणे अनन्तशक्तये कृष्णाय वासुदेवाय योगानां पदये नमः इत्युक्त्वा तं परिक्रम्य पादस्पृष्ट्वा स्वमौलिना अनुज्ञाप्त विमानाश्रयम् आरुहत् पश्यतां नृणां कृष्णभजनं प्राह भगवान् देवकीसुतः ब्रह्मण्य देव धर्मात्मा राजन्यान् अनुशिक्षयन् तज्जनं पद ब्रह्मस्त्वं भुक्तमक्ष्णैर्मनोगतिः देजीयस्व अभिगमतः साक्षामीश्वरमानिनां नाहं हालाहलं वन्दे विषं यस्य प्रतिक्रिया ब्रह्मस्महि विषं प्रोक्तं नास्य प्रतिविधिर्भुवि हीनस्ते विषमत्तारम भक्ष्णिरद्भिः प्रसां कुलं समूलं दहति ब्रह्मस्पारणि भावकः ब्रह्मस्वन्दराणिज्ञातं भक्तं हन्ति त्रिपुरुषं प्रसख्यत्व बलात् भक्तं दशपूर्वान् दशापरान् राजलक्ष्म्यादन्ता आत्मपादम विचक्षते हरियन्ते अभिमन्यन्ते ब्रह्मस्वं साधु बालिशः कृष्णन्ति यावत् पांसुन् ग्रन्थन्ताम् अशुबिन्दवः ग्रन्थतां कृष्णन्ति यावतः पांसुन् ग्रन्थताम् अशुबिन्दवः हे प्रणुः यदव्यक्तीनां वदान्यानां कुडुम्बिनां राजकुल्याश्चः तावत् हप्तानिरङ्कुशाः कुडिम्बिभागेषु पच्यन्ते ब्रह्मादाय अपहारिणः स्वदत्तं परदत्तं वः ब्रह्मवृत्तिं हरेश्च यः षष्टिवर्षसहस्राणि विष्टायं जायते कृमिः न मे ब्रह्मदलं भूयात् यत् गृहात् अल्पायुषो धरः पारिजाताच्युता राज्यात् भवन्त्युत्तेजिनो अहयः विप्रं कृताकसमपि नैव दृश्यते मामकाः पराजित न मे ब्रह्मधनं भूयात् यत् गृहात् अल्पायुषो नरः पराजिताश्च्युतः राज्यात् भवन्त्युत्तेजिनो अहयः विप्रं कृताकसमपि नैव दृश्यते मामकाः अन्तं बहु सपन्तं बहु नमस्कृत नित्यशः यदाहं प्रणम्ये विप्रान् अनुकालं समाहितः न तथा न वद यूयं च यो अन्यथा मे स दण्डवाक् ब्राह्मणात्तो हर्तारं पादयत्युतः अजानन्तमपि मृगण्टकं ब्राह्मणगौरिव एवं विश्राव्य भगवान् मुखद्धो द्वारगोदसः पावनः सर्वलोकानां विवेश यजमन्तिरं श्रीहरिनम शमः गोविन्द गोविन्द अथ पंचषष्टितमोऽध्यायः श्रीशुकोवाच फलपत्र गुरुश्रेष्ठ भगवान् रथमस्तुतः सरुतरुक्षुरुद्गण्डः रव्यो नन्दगोकुलं परिष्वक्तचिरोद्गण्डैर्गोभिर्गोभिर्येव च राम अभिवाद्य पदराव आशीर्भिरभिनन्दितः चिरन्नः पाहितासर्गे असर्गस्वाणुजो जगदीश्वरः इत्यारभ्याङ्गमालिक्य यत्र हे शिशिचतुर्जलिः ओवृत्तं च विधिवत् जवेष्टर् अभिवन्दितः यदा सख्यं यदा सम्बन्तमात्मनः समुपेत्याद गोपालान् हास्यहस्तौ गृहादिभिः विश्रान्तं सुखमासीनं प्रत्युपागतः पृष्टाश्चाणामयं स्वेषु प्रेम कथकथया गिरा कृष्णे कमलपत्रक्षे सन्न्यस्ता अखिलराधसः
सैन्यस्ताखिल राधसः कश्चिन्नः बान्धवा राम सर्वे कुशलमासते कच्चित् स्मरतो रामः यूयं दारसुधा निदाः दृष्टकंसः हतप्राभः दृष्ट्या मुक्तः सौर्जनः यहत्य निर्जत्य रिपुणि दृष्ट्या दुर्गं समाश्रितः गोप्य हसन्त्य प्रचु रामसन्दर्शनात् तदाः कच्चिदास्ते सुखं कृष्णः पुरस्ते जनवल्लभाः कश्चित् स्मरति बन्धून् तदरं मातरं च सः आप्यसो मातरं द्रष्टुं सकृताप्यागमिष्यति अविवः स्मरते अस्माकम् अनुसेवाम महाभुजः मातरं पितरं प्रातरं पतिन पुत्रान् ससुरभि यदत्य जहिमे दासस्कर दुस्त्यजन् स्वजनान् प्रभो दानः सत्यपरित्यज्य गतः सञ्जन सौहृदः कथं नु तादृशं स्त्रीभिर्न शक्येत भाषितं कथं न कृष्णन्ति अनवस्थिता आत्मनो अचक्रदग्नस्य बुधा पुरस्त्रियः कृष्णन्ति वै चित्रकथस्य सुन्दरस्मितावलोहो स्वसितस्मरातुराः किं नस्तत्कथया गोप्यः कथयता परः यात्यस्माभिः विना कालः यत् तस्य तथैव पुनः इति प्रकाशितं सौर्यजल्पितं चारुनिरीक्षितं कदिं प्रेम फले स्वङ्गम स्मरन्त्यो रुदस्त्रियः सङ्घर्षणस्तः कृष्णस्य सन्देश हृदयङ्गमिः सान्त्वयामास भगवान् नानानुनय कोपितः त्वौ मासौ तत्र चावात्सिन् मधुमाधवमेव च रामक्षवास भगवान् कोपिनं रतिमावहन् पूर्णचन्द्र कलां पृष्ठे ओम विधि खंडवायुना यमुनोपवने रेमे सेविते श्री गणेशपतः वरुण प्रेषदा देवी वारुणि रक्षकोडदात् पतन्ति तत् वनं सर्वं स्वगन्तेन अत्यपासयत् तं गन्तं मधुताराय वायुनोपहृतं बलः आक्रोयोपगतस्तत्र अरुणाभिः समं पवो अपगीयमाणचरितं मणिदाभिः हलायुधः मनुष्यवचरतः श्रीभो मदविह्वललोचनः शक्येक कुण्डलो मत्तो वैजयन्ते च मालयः पिप्रत् श्वेतमुखाम्बोजं श्वेतप्रालयभूषितं स आजहाव यमुनं जलक्रीडार्थं ईश्वरः निजं वाक्यम् अनातृत्य मत्त इत्यापगां बलः अनागतं हलाक्रेण कुपितो विचकर्षः भावित्वं माम अभक्त्यः यन्नायासि मया आहुदा यशत्वं दाङ्गलाक्रेण सतता कामचारिणीम् एव निर्भत्सिता भेदः यमुना नदीतनम् उवाच चकिता वाचं भजिता पादयोर्नृप राम राम महाभगवान् जन जानिद्धव विक्रमम् यशैकांशेन व्यततः जगत्पतेः परं भावं भगवन् माम् अजानतीं वक्तुमर्हसि स्वात्मनः प्रपन्नं भक्तवत्सल ततो विमुञ्चत् यमुनां व्याचितो भगवान् बलः यजकाः जलं स्त्रीभिः हरिणिभिरिवे पराट्टे कामविहृत्य सलिलात् उत्तीर्णायासिदाम्बरे पोषणानि महार्काणि ततो कान्ति शुभां सजम् असित्वा वासते निर्हे मालामामुच्य काञ्चनीम् तेजस्फलं कृतो लिप्तः माहेन्द्र इव पारणः आत्याविदृश्यते राजन् यमुना आकृष्टपद्मना पडस्य अनन्तविद्यस्य विद्यं सूचयति बहिः एवं सर्वानुजन्षा यादा एगैव रमदव्रजे रामचाकृत्यचित्तस्य माधुर्यै प्रजयोषितां श्रीहरि नमः शम्भो गोविगाजीवन गोविंद गोविंद जय जानकी जय जय राम राम आदर्शन्ते षष्ठतमोऽध्यायः श्रीशुभवाच अन्तर्वजं गदे रामः करुषाधिपतिर्नृप वासुदेव अहमित्यज्ञो दूतं कृष्णाय मुप्राहिनोत् त्वं वासुदेव भगवान् आवितीर्णो जगत्परिहि प्रस्तोपितो बाले मेन आत्मानम् अच्युतम् इदोदं च प्राहिणोन्मन्दः कृष्णाय व्यक्तवत्मने द्वारकायां यथा बालसन्दृभः बालकृत अबुधः तदस्तु द्वारकामेत्य सभायाम् अस्थितं नृपं कृष्णं कमलपत्राक्षं राजसन्देशम् अब्रवीत् वासुदेव अवतीर्णो अहम् एक ये वनं चापरः बोधनम् अनुकम्पार्थमन्तं तु नित्यापितामन्त च यानि त्वम् अस्मत् चिक्ष्णानि मौट्यात् विवर्षि सत्वतः त्यक्तैः मां त्वं शरणं नो चेत् देहि ममाहवं शिशुवाच कथनं तत्त्वाहन्य पौण्डकस्य अल्पतिमेधसः उकर्षणादय सप्तः बुच्चैर्जघसुस्तदा उवाच जोदं भगवान् परिहासो कथामनो उत्सक्ष्ये मूढ विचक्षणे यस्त्वम् एवं विगतसे मुखं तदाभिधायाज्ञ
तथा याज्ञ अंगकृत्र बलिवृतः सैर्शेषे हतस्तत्र पविदात् शरणं सुनाम इति स्तोतस्तदाक्षेपं स्वामिने सर्वमाहरत् कृष्णो अभिरथमास्ताह काशीम् उपजगामः पौण्ड्रग्राभिः तदुद्योगम् उपलभ्य महारथः अक्षयिनीभ्यां संयुक्तो निश्चक्राम पुरातकृतम् तस्य काशीपतिर्मित्रं भाष्यग्राहो अन्वयान् नृप अक्षयिनीभिः अवश्यत् पौण्ड्रगं हरिः संगरि असित चंगर असिगदा संग सांग श्रीवत्सत्योपलक्षितम विप्राणं कौस्तुभमणिम वनमाला विभूषितम कौसये वाससी विदेहे वसानम गरुडध्वजम आमूल्य मौल्य मौल्यापरणं स्फुरन् मकरकुण्डलम दृष्ट्वा तमात्मनस्तुल्यवेषं कृत्रिमम् आस्थितं कदा नडं लब्धकदम भुजहासपुरुषं हरिः शूले गदाभिपरिगः शक्तिरुष्टिप्रासदोमरिः आशिभिः पच्चिशैर्बाणैः प्राहरन्नारयो हरिं कृष्णस्य तत्पौण्ड्रक काशीराजयोर्बलम् अजस्यन्दन वाजिपत्तिमत् गदासि चक्रेषुभिर् आर्तयत् पुरुषं यदा युगान्ते उदबुक् पृथक् प्रजाः आयोधनं तत्र दवाजिकुञ्जरतिवत् गर्वश्रैर् अर्णाभखण्डितैः अपस्थितं मोदवहं वनस्मिनम् आक्रीडनम् उदपतेरिवल्पणम् अधः पौण्ड्रकं सौरिर्भोः अधः पौण्ड्रकं सौरिः भो पौण्ड्रक यद्भवान् बोधवाक्यान् मामहतान् यास्त्रान् उत्सृजामि ते त्याजेष्य अभिधानं मे यत्तयाज्ञमृषातुतम् अजाम शरणं दैत्य अद्य यदि नेच्छामि संधिकम् यदि क्षत्वा शतिर्बाणैर्विरधिकृत्य पौण्ड्रकम् शिरावृच्छत् गदाङ्गेन वज्रेणेन्द्रो यदा गृहे तदा काशीपदे कायच्छिरः उत्कृत्य पत्रभिः न्यपादयत् काशीपद्यं पद्मकोशमिवाणिरः एवं मत्सरणं हत्वा पौण्ड्रकं ससकं हरिः द्वारकमाविशत् सिद्धिर्यीयमाण कदामृतः स नित्यं भगवद्ध्यानं प्रत्यस्ताखिलबन्धनः विप्राणस्य हरे राजन्यस्वरूपं ब्रह्मयो अभवत् शिरपतितम् आरुह्य राजद्वारे शकुन्तलं किमिदं काश्यप वक्तुमिति संशिष्यते जनः अक्षकाशीपते चात्रमहिष्यपुत्रपन्तवः पौराश्चः अदा राजन् नादनादेति परारुदन् सुदक्षिणस्तस्य सुधः कृत्वा संस्थाविधिं पितुः निहत्य पितृहन्तारं यास्याम् अभिचितिं पितुः इत्यात्मना अभिसन्ताय सोपाध्यायो महेश्वरं सुदक्षिणो अर्चयामास परमेण समाधिनः भेदः अभिमुक्तभवंस्तस्मै वरमदात्तभवः पितृहन्त्रो वधोपायं स बभ्रः परमेक्षितं दक्षिणाग्निपरिसर ब्राह्मणैः समुद्रत्वचम् आविचारविधानः स चाक्निः प्रमदेर्कृतः साधयिष्यते सङ्कल्पम् अब्रह्मण्ये प्रयोजतः इत्यादिष्टस्तदा चक्रः कृष्णयाभिचरण प्रति अद अक्षरत्युतः कुण्डान् मूर्तिमान् अधिभीषणः हप्तताम्रशिखास्मश्रु अंगारोद्गारिलोचनः दंशोक्रं गगडी दंड अडरास्यः स्वजिह्वया आलिखिन्नस्कृतिः स्नग्नो विदन्वस्त्रीशिखं ज्वलन् पद्मं तालप्रमाणाब्जं कम्पयन् अवनीदलं स्वाप्यतावत् प्रदोद्बोधेत्पारकं प्रदहन् दिशः तमविचारदहनम् आयन्तं भार्गवसः विलोक्यः ततः सर्वे वनदाहे मृगा यदा अक्षयसभायां क्रीडन्तं भगवन्तं भयातुरः त्राहि वित्रिलोकेश लक्ष्मीप्रदहतपुरमे तत्त्वा चञ्चलवैक्लव्यं दृष्ट्वा स्पाणं च सात्वसं शरण्यसम्प्रहस्त्याः मापेष्टित्यभिदास्म्यहं सर्वस्यान्तर्बहिः साक्षीकृत्यं माहेश्वरीं विभुः विज्ञाय तत्पिकादात्तं पार्श्वस्थं चक्रमादिशत् तत् सूर्यकोटिप्रतिमं सुदर्शनं जाज्वल्यमानं प्रलयाणलप्रभं स्वेदेशसखं खगवो अदरोदसी चक्रं मुखन्तास्त्रं मदाग्नि मार्तयत् प्रतिहतस्य अतङ्गबाणेरस्त्रोजसा भक्ष्णमुखो निवृत्तः वाराणसीं परिसमेत्य सुदक्षिणं तम सद्दिग्जनं समदहत् सुकृतो अभिचारः चक्रं च विष्णुस्तदनं प्रविष्टं वाराणसीं साट्टसबालयापणां गोपुराट्टलक कोष्ठं सङ्कुलं सघोष हस्त्यास्परदान्नशाल सघोष्ठ
अस्ति अश्वरथ अन्नशालाम् अन्नशालाम् तत्वा वाराणसीं सर्वां विष्णुचक्रम सुदर्शनम भूय पार्श्वमुभाम् उपादिष्टत् कृष्णस्य कृष्णकर्मणाः एतत् श्रावयन्मत्यम एतत् श्रावयन्मत्य उत्तमश्लोक विक्रमम् समाहितो वा शृणुयात् सर्वपपिः प्रमुच्यते। श्री हरे नमः शर्म शर्म गोपिकार्जुन गोविंद गोविंद। अथ सप्तदशशीतमोऽध्यायः राजोवाच भूयः श्रोतुमिच्छामि रामस्य अद्भुतकर्मणः अनन्तस्य अप्रमेयस्य यदं यत् कृतवान् प्रभुः। श्रीशुकोवाच नरकस्य सभोगस्य तत्पितो राम वानरः सुग्रीव सचिव स्वादः भ्राता महेन्द्रस्य प्रीत्यवान् सख्युसो अवचितिं कुर्वन् वानरो राष्ट्रविप्लवं परक्रामाकरान् घोषणादहत् लक्ष्मीमुत्सृजन् क्वचित् सशैलान् उत्पाट्य दैद्येशान् समसौर्णयत् अनन्तान् सुतरामेव यत्र अस्ते पुत्रमित्रः हरिः क्वचित् समुद्रमध्यस्थः तर्प्यम् उक्षिप्य तज्जलं येषां नाहायत प्राणः वेलाकुलानं मज्जयत् आश्रमान् ऋषिमुख्यानाम् कृत्वा भक्ष्णवनस्पतिम् अदोषयस सुकृन्मूत्र रक्तिन् वैधानिकान् कलः पुरुषान् योषयति तप्तः स्माभूत् द्रोणिगुहास सह निक्षेपचाप्यदाश्चैलैः यशस्कारिव कीडगम् एवं देशां विप्रकुर्वन् दोषयंश्च कुलस्त्रियः श्रुत्वा सुरतं गीतं गिरिं रैवतकं ययो तत्र पश्यतु यदुपदिं रामः पुष्करमालिनम् सुदर्शनीय सर्वांगम अरुणायुधम मध्यकम गायन्तं वर्णं व्यक्तः पदविफललोचनम विप्राजमानं वपुषा प्रभिन्नमिव वारणम दृष्ट साहां रखः साहां आरूढः कम्पयन् द्रमान् चक्रकलकला शब्दमात्मानं सम्प्रदर्शयन् तस्य दाष्ट्यं कवेर्वीक्ष्य धरण्यो जातिचापलाः आशप्रियः जवजहसुर्बलदेव परिग्रहः दाह्यालयामास कविर्वृक्षभिः सम्मुखादिभिः हर्षयन् स्वगतं दासं रामस्यच निरीक्षितः तं ग्राम्ना ब्राहरत् कृतो बलः प्रहृतं बलः स वञ्चयित्वा ग्रामाणं मदिराकलशं कविः गृहीत्वा हेलयामास दूतस्त्वं कोपयन् हसन् निर्वृत्य कलशं दृष्ट्वा वासंस्य आस्पालयत् बलं हदति कृत्य बलवान् विप्रचक्रे मदत्ततः तं दास्याभिनयं दृष्ट्वा देशंश्च तत्तुपत्रतान् तत्त्वमसनमादत्तमहलं चारि जिगांसया विविध अभि महाविधिः सालमुत्यम्य पाणिना आप्यते तरसा तेन बलं मुत्नि आधारयत् तं च सङ्कर्षणं मुत्नि पतन्तम् अचलो यथा प्रतिचक्राः बलवान् शृणन्ते नाहनश्च तत् मुसलाहदम् अस्तिष्को विरजः रक्तधारयः विरर्यदा गौरिकाया गैरिकैः प्रहारं नाणचिन्तयन् पुनरन्यं समुक्षिप्य गत्वा निष्पत्रं मोजसा तेन हणत् सुसंवृतस्तम बलः सतताचिनत् तदन्येन हरुषा जक्तं तञ्चापि सतताचिनत् एवं यच्चन् भगवतः भक्ते पुनः आकृष्य सर्वतवृक्षान् निर्वृक्षम् अकुरुत् वनं तदा अमुञ्चत् चिलावर्षं बलस्योपर्यमाश्रितः सर्वं स्वर्णयामास लीलयामसलायुधः स बाहुतालसङ्कासो मुष्टिकृत्य अभीश्वरः आसत्य रोहिणीस्पुत्रं प्राप्तं वक्षस्यारूरुजत् यादवन्त्रापितं दौर्प्यं त्यक्त्वा मुसललाङ्गले जत्रा वप्यात्तयत्कृतः स्वापदत् रुद्रममन् चकम्बेतेन पतदा षडङ्गः स वनस्पतिः पर्वतकुलसाद्वः वायुना नौरिवाम्पसि जय शब्द नम शब्द साधु सत्यति चाम्बरे सुरसित्तं मुनीन्द्राणम् आसित् कुसुमवर्षिणाम एवं निहत्यत्यविदं जगत् यदि करावहं संस्तूयमाण भगवन् शनैः स्वपुरमाविशत्। श्री हरे नमः शर्म शर्म गोपिकार्जुन गोविंद गोविंद। अथ अष्टादशतमोऽध्यायः। श्रीशुवाच दुर्योधनसुधां राजन् लक्ष्मणं समितिं चयः स्वयंवरस्ताम् आहरत् साम्बो जाम्बवती सुतः कौरव कुपिता वोचे दुर्विनीतो अयम् अद्भुतः कदति कृत्येन कन्याम् अगामम् आहरत् बलात् बध्नीतेमं दुर्विनीतं किं करिष्यन्ति प्रश्नयः यो अस्मत् प्रसादोपचितं तत्तं न भुञ्जते महिम निगृहीतं सुतं श्रुत्वा
यत्येष्यन्ति वृष्णयः दक्षिणकल्पा समं यान्ति प्राण इव सुसंयुताः इति कर्णः शलो भूरिर्यक्तकेतुः सुयोधनः साम्बमारे बिरे पत्तम कुलवृत्ता अनुमोदितः दुष्मानुधावतः साम्बो दातराष्ट्रान् महारथः प्रकृत्य रुचिरं चापंस्तस्तु सिंह इवैकलः तां ते चक्रुक्षभः कृत्यश्रेष्ठदृष्ट्येति भाषिणः आसत्य तन्पुनः पाणौ कर्णाकृण्य समागिरन् स्वावित्त गुरुश्रेष्ठ गुरुभिर्यतनन्तरः आचिन्त्यार्भः सिंह शत्रुमुखेरिव यस्वर्जरुचिरं चापं सर्वाणि विप्यादः सायकैः कर्णादेन शत्रुदान वीरं स्थावद्भिः युगपत् पृथक् चतुर्भिश्चतुर्ः वाहन एकैकेन च सारथिन् रदिनश्च महेशवासंस्तस्य तत् अप्यभोजयत् तां तदेव रथं चतुरो हयन् एकस्तु सारथिं चक्रे चिच्छेदान्यः सरासनं तां वत्वा प्रतिकृत्य कृच्छेन गुरवौ इति कुमारं स्वस्य कन्यां च स्वपुरं जयिनो आविशन् तत्सत्त्वनारदोक्तेन राजन् सञ्जातमन्यवः पुरन् प्रत्युद्यमं चक्रुर उग्रसेन प्रचोदिताः शान्ते तत्तान् रामः सन्नत्तान् वृष्टिपुङ्गवान् नैच्छतु कुरुणं वृष्टिनं कलिमलापहः जगामः हस्तिनपुरम् अदेनादित्यवर्चसा ब्राह्मणैः कुलवृत्तस्य वृतश्चन्द्र इव गृहे गत्वः खजाह्वयं रामः बाह्योपवनमास्थितः उत्तमं प्रश्यामास तत्र राष्ट्रमुपबुत्सया यो अभिवान्त्याम्बिकापुत्रं भीष्मं द्रोणं च बाह्लिकं दुर्योधनं च विधिवत् रामम् आगतम् अब्रवीत् ये आदिप्रेतस्तमागम्य प्राप्तं रामं सुहृतमं तमर्चयित्वा अभियुः सर्वे मङ्गलपाणयः तं सङ्गम्य यदान्यान्यं कामाख्यं च निवेदयन् तेषां ये तत्प्रभावक्त्यः प्रणेमः शिरसा बलं बन्धं कुलशिलन्नः श्रुत्वा पृष्ट्वा शिवमणामयं परस्परमदो रामो बपाशे अभिक्लबं वचः वक्रसेनाक्षिदेशेषु यत्त्वा आज्ञापयत् प्रभुः तदव्यकृतिः श्रुत्वा दुर्गत्वं मा विलम्बितं यज्जोयं बहवस्तेकं चित्पादर्मेण धार्मिकम् अवत्तिदात तन्मृष्यः बन्धूनाम् ऐक्यकाम्यया वीर्यशौर्य बलनत्त आत्मशक्तिमसमं वचः कुरव बलदेवस्य दिशां योचुः प्रकोपितः अहो महच्चित्रमिदं कालगत्या दुरत्यया आरुरुक्षत्युबाणते वै शिरो मुकुटसेवितम् आरुरुक्षत्युबाणते वै शिरो मुकुटसेवितम् एते यौनन सम्पत्तः सह सय्यासनाः वृष्णयस्तुल्यतां तीरः अस्मतत्तं दुपासनः चामरभजनः सङ्गमादपत्रं च पाण्डुरम गिरिडमासनं संयम भुञ्जन्ति अस्मत्युपेक्षयः अलं यतनं नरदेव लाञ्छने पादप्रतिभिः परिणाममेवामृतं व्यासप्रसादो भुचिता ये यादवाः आज्ञापयन्त्यत्य गतत्रपापत हदामिन्द्रभिः गुरुभिः भीष्मद्रोणार्जुनादिभिः अदत्तम अवरुन्तीत सिंहग्रस्तमिवोरणः शिशुवाच जन्मबन्धुर्श्रियोन्नत्तं मदास्ते परदर्शभः आशाव्य रामदुर्वाच्यम् आसप्य परमाविशन् दृष्ट्वा पूर्णं दौशील्यं श्रुत्वा वाच्यानि चाच्युतः अवचत्वापसंवृत्तो दुष्प्रक्षे प्रहसन् मुहुः नूनं नानामदोन्नतः शान्तिं यच्छन्त्यसाधवः तेषां हि प्रथमो दण्डः पशूनां लघुडो यतः अहो युधन् सुसंवृत्तान् कृष्णं च कुपितं शनैः शान्तित्वा अहमेतेषां सममिच्छन् निहागतः देवः मन्दमतिः कलहा विरता तं मामापक्षाः मुहुर्दुर्भाषान् मानिनो अब्रुवन् न उग्रसेनकलः विभुर्भोजवृष्ट्यान्तकेश्वरः सक्रतिः कुलकपालः यास्यादेशानुपत्तिनः सधर्म आक्रम्यदेकेनः पारिजात अमराङ्कृपः आणिकपूर्जितयोसो असोर्न किलात्यासनाखनः यस्य पादयुगं साक्षात् श्रीरूपस्ते अखिलेश्वरी न सनार्हति किल श्रीशुः नरदेव परिच्छदान् यस्याङ्घ्रि पङ्कजरजो
अखिल लोक पाले मौल्योत्तम तदम उपासितं तीर्थतीर्थम ब्रह्म भव अहमपि यस्य कला कलायाः श्रेष्ठोत्पहेम चिरमस्य नृपासनं क्व पंचते गुरुपे तत्तं भूगण्डम प्रश्न कलह भवान है किल वयम स्वयं तो कुरवर्षिरः अहो ऐश्वर्यमत्तनं मत्तनमिव मानिनम असंबत्ता गिरो रक्षः कः सहेदाणु सासित आद्यनिष्कौर्गं प्रत्यम हरिष्यामीत्यमर्षितः रहित्वा हरमुत्तस्थो दहन्निव जगत्त्रयं लाङ्गलाक्रेण नगरम उत्पितार्य अजाह्वयं विजगर्ष स गङ्गायं प्रहर्ष्यन्नमर्षितः तलायानं विवागो गङ्गायं नगरं पतत् आकृष्यमाणम् आलोक्यः गौरवा जातसम्भ्रमः तमेव शरणं चक्मः सकुटुम्ब विजयविषवः सलक्ष्मणं पुरस्कृत्य साम्बम् आञ्जलेयप्रभं राम राम अखिलाधरः प्रभवं च प्रभवन्न विदामदे मूढानन्न कुपत्तीनां सन्तमर्हस्य अतिक्रमं सुत्युत्पत्त्याप्ययाणं तमेघो हेतुर्निराशयः लोकान् क्रीडनगाणीशः क्रीडस्ते पतन्ति तमेव मुत्नादीत् त्वमेव मुद्नीतम् अनन्तः रेडिया भूमण्डलं विवर्षि सकर्षमुत्तन् आन्देशय स्वात्मने वृत्तविस्पः शेषातिरियः परिशिष्यमाणः को वस्ते अखिलशिक्षार्थं न तेषन्न च मत्सरात् विप्रत भगवान् सत्त्वं स्थितिपालन तत्परः नमस्ते सर्वभूतात्मन् सर्वशक्तिधराभ्ययः हराभ्यय विश्वकर्मण्य नमस्ते अस्तु त्वां वयं शरणं गताः विश्वकर्मण्य नमस्ते अस्तु त्वां वयं शरणं गताः शिशुवाच एवं प्रपन्नैः संविक्ते वेपमाणयानिर्बणबलः एवं प्रपन्नैः संविक्ते वेपमाणयानिर्बलः असाद सुप्रसन्नो मा वैष्णत्यभयं ततो दुर्योधन पारिवर्कं कुञ्चरान् षष्टिहायनान् अदो च द्वादश सदान् आयुधानि तुरङ्गमाण रदानं षट्सहस्राणि लोकपाणं सूर्यवक्षसां दासेनं निष्कण्ठिनं सकर्षं दुहितृवत्सलः अधिगृह्यते तत् सर्वं भगवान् सात्वतसभः स्वसुत सशसप्रागात् सुहृद्भिरभिनन्दितः तदा प्रविश्य स्वपरं हलायुधः समेत्य बन्धुन अनुरक्तचेतसः ससंस सर्वं यदुभङ्गमाणं मध्य सभायं कुरुषे स्वचेष्टितम् अत्याविच्य परं स्वेदत्त सूचयत् रामविक्रमं समुन्नतं दक्षिणतो गङ्गायाम् अनुदृश्यते श्रीमद्भागवते महापुराणे पारं संहितायाम् असमस्कन्धे उत्तरार्धे हस्तनपुरकर्षणं रूप संघर्षण विजयो नाम अष्टषष्टितमोऽध्यायः। श्री हरे नमः शरण नमः गोविगाजीवस्मरणं गोविंद गोविंद जय जय जानिकांत स्मरण जय जय राम राम। भगवान की जय। சரி இதோட நம்ம கொஞ்ச நேரம் ரிலாக்ஸ் விட்டு பாராயணம் பண்ணலாம். முதல் பாகம் படிச்சுட்டு அப்புறமா நடுவில் கட் ஆயிடுச்சு. ரெண்டாவது பாகம் படித்து வரைக்கும் படிச்சிருக்கோம். அதனால் ரொம்ப நேரம் படிச்சிட்டோம். கொஞ்சம் பாக சாத்தி பண்ணிட்டு கொஞ்சம் பசி ஆறிட்டு அப்புறமா வந்து பாராயணம் பண்ணலாம். ராம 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 ஸ்ரீராமநாம சங்கீதம் की जय, श्रीमद् भागवत भगवान की जय, साधु साधु की जय, राम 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 राम।